अमृतं वच्मि सत्यं वच्मि अवतारम् अवतारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मया तं आनन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादिदेवोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तन्मोहनायते सर्वं जगदिदं तद्वस्तिष्ठति सर्वं जगदिदं वैतिष्ठति सर्वं जगदिदं वैतिष्ठति त्वं भूमि आपो नरो निलो नभः त्वं जलानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारः त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमाः त्वं ब्रह्मस्वरूपं गणानि पूर्वमुच्चार्य वदानि तदनन्तरम् अनुस्वारा परमरामि अर्धेन्दुविस्तृतं कायेन रुद्धम् एकतत्त्वमसृरूपम् गकारारूपम् अकारो मध्यमरूपम् अनुस्वारशाकरेन्द्ररूपम् विद्युदरूपम् नादसन्नादमेकादशनिशायिषिगणविद्या गायत्री छन्दः गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं प्रदं हस्ते स्मरणं कुशकधरं रक्तमोदनं शुक्लकर्णकं प्रभवासनं रक्तकर्णानि पुष्पैः भक्तानुगम्भीरं देवं जगत्कारणमच्युतम् आविर्भूतं च सुषादं प्रकृते पुरुषात्परम् एवं ध्यायनीयो नित्यं स योगी योगिनां पराः नमो गणपते नमः नमस्तपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने श्रीवरदन्ताय श्रीवरदन्ताय नमो नमः।